ना सिंह प्रभुश्रीमानेशव पुरुषोत्तमानुर्भूता संव स्वयंभूषम्पुरारीत्या पुष्कराक्षो महास्मिना अनारिदनो दार दा रुत्तमा अप्रयो हि श्रीकेश पद्मनाभो अमर प्रभो विश्वकर्मा मनुस्वश्च विश्वस्तो ध्रुवा अध्याय कृष्णो लोहिलाक्ष प्रदर्धना प्रभूदस्त्रिकरबुद्धा पवित्रम् मङ्गलम् परम् ईशान प्राणदप्राणो ज्येष्ठ श्रेष्ठ प्रजापनि हिरण्यगर्भो भो गर्भो माधवो मधुसूचना ईश्वरो विक्रमे धन्ये मेधामि विक्रम क्रमा अरुत्तमो दुरादर्श कृतज्ञा भवान् सुरेश शरणं शर्मा विश्वरेधा प्रजाभः अह संवत्सरो व्या प्रत्ययः सर्वदर्शना अजः सर्वेश्वरसिद्धसिद्धि वृषा

वेदो वेदविदाम् विदम् लिङ्गो वेदाङ्गो वेद विकी धर्माध्यक्ष कृता कृता चतुरात्मा चतुर्व्यूह चतुर्द्रंष्टा चतुर्भुजा राजिष्णुर्भोजनम्बोधा स विष्णुर्जगदािजा विश्वयोनि पुनर्वसो उपेन्द्रो वामन प्राशु वश्च गिरुर्जिदा अरीन्द्रसंग्रहः सर्वोगात्मा नियमो यमः वेद्यो वैद्य दशना योगी मातवो मधु अनीन्द्रियो महामायो महो महाबला महाभया महाबुद्धिर्महावीरो महाशक्तिर्म महा अनिर्देश्य वपुश्रीमानमे आत्मा महाविदे महेशासो महीभर्ता भर्ता अनिरुद्ध सुरानन्दो गोविन्दो गोविदाबलि मणिजदमनो हंस सुवर्णो बुधगोत्तमा हिरण्यना प्रस्तपा पद्मना पप्रजापति अमृत्युः सर्वदृसिंहासन्ता सन्धि मा अजो दुर्मस्ता विश्रुदात्मा सुरारिः गुरुर्गुरुतमो नाम सत्य सत्य पराक्रमा निमिषो निमिष स्वर् श्रीमा न्यायो समीरणा सहस्र मूर्धा विश्वात्मा सहस्राक्षत् सहस्रवान् आवर्तरो निवृत्तात्मा संवृत संभ्रमर्धना अह संवर्सरो मे अनिलो धरणीधरा सुप्रसाद प्रसन्नात्मा विश्वदृग्विश्व भुग्भि सत्कर्ता ो प्रमेत्मा विशिष्टः शिष्ट विश्व सिद्धान्त सिद्धसङ्गन्थ सिद्धिः सिद्धि वृषभो वृषुर्वृष पर्व वर्धनो वर्धमानस्य विविक्तस्तु सुबुजोदुर्धरो वाग्मि महेन्द्रो वसुरो वसु नैतरो गो बृहद्रो वशिभिष्टप्रकाशना ओजस्ते जो गिरितर प्रकाशना।, प्रकाशना प्रतापना वृद्धस्पष्टाक्षरो मन्द्र सङ्ग्राम् ृतां शुद्भवो भानु बिन्दु सुरेश्वरा औषधं जगद सेदु सत्य धर्म पराक्रमा भूत पवन पावनो नया कामः कामृक् कामा काम प्रभु युगादिद्युगावर्तो नैगमायो महाशना अदृश्यो वित्तरूपस्य सहस्र जीवनन्दने ऋष्टो विशिष्टशिष्टेश्च शिखन्येन कुशो वृषा क्रोधः क्रोदकृता विश्व बाहुमहीधरा प्राणदो वासवानुष्ठानम् अप्रमत्त प्रतिष्ठिता स्कन्द स्कन्द दुर्यो वरदो वायुवाहना वासुदेवो बृहद् भानुर् आदिदेव पुरन्दरा अशोकस्तारणस्तार शूर अनुकोलश्च पद्मनिभीक्षणा पद्मना भूरिदक्ष पद्मगर्भशरीर वै महत् विरुतो वृत्तात्मा महक्षो गरुडा अदुरक्षर भोपी समयज्ञो हृत्मी सर्वलक्षणलक्षण्यो लक्ष्मीवान् समिलिञ्जया वृक्षरो मार्गो हे दुर्दामोदय सः मवीररो महाभागो वेगवानमिदाशना उद्भवः शोभणो देवः कारणम् कर्ता ो गुहा व्यवसायो व्यवस्था संस्थानस्थानदो ध्रुवारति परम स्पष्ट तुष्ट पुष्टक्षणा रामो विरामो विलदो मार्गो नयो नयो नया वीरः श्रेष्ठो धर्मो धर्म विदुत्तमा वै गुण्ड शत्रुघ्नो वा व्याप्तो वायुरधुक्षजा ऋधुः सुदर्शनता परमेष्ठी परिग्रह उग्रः संवत्सरो दक्षो विश्वामो विश्वदक्षिणा विस्तारस्तावरस्तानु प्रमाणम् बीजमव्ययम् अर्थो नक्तो महाकोशो महाभोगो महाधना अनिर्विन्दः सविष्टो भूर्मयोः महाशामक्ष्यामः समीहना यज्ञयि ज्यो ममेजश्च कृशी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुवृतस् सुमुखः सूक्ष्म सुखोषः सुकृतः सुखो मनोहरो जिनक्रोभो वीरबाहुर्विलारणा स्वापनो व्यापि नैकात्मा नैकर्मक कर। वत्सलो वत्सलो वत्से रो धरीश्वर धर्मक धर्मक धर्मी सदं सक्षरमक्षरम् अभिज्ञाता सखसांशु कृता गवस्तिरिमित्सत्वस्त सिंहो भूद आदिदेवो महादेवो देवेशो देव बुद्गुरु उत्तरो गो बृद्भुप्त ता ज्ञानकण्यपुरातना शरीरभूत सबीन्द्रो भूरिदक्षिणा सोमपोतः सोमः पुरुजित्पुरु सप्तमा विनयो जयः सत्यसन्धो बाखः सप्त दम्पती जीवो विनयिता साक्षी मुकुन्दो मिलविक्रम अम्भोनिभिरनन्दत्म महोदतिशयोऽगा अजो महत्कस्वाभाव्यो जिदामित्रप्रमोदन आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमा महर्षिकपिलाचार्य कृतज्ञो मे दिनीपदे त्रिभदस्त्रशाध्यक्षो महाशृङ्गदान्त महाबराहो गोविन्द स्वशैलः कनगाङ्गदी तु गभीरो गहन गुप्तश्चक्रगधाधरा वेदासाङ्गोदिदः कृष्णो दृढः सङ्कर्षणच्युदा वरुणो वरुणो वृक्ष पुष्कराक्षो महामना भगवान् बगहानन्दि अनमानीहलायुधा आदित्यो ज्योतिरादित्य सहिष्णुर्यति सप्तमा सुधन्वाखण्ड परशुद्धारुणो द्रिविनः प्रदा विभस्त सर्वधिज्ञा निजा त्रिसामः साम कस्साम निर्वाणम्भेष सन्न्यासकृ समस्याम् इष्टा शाम्भिः परायणम् कुमुदः कुवलेशया गोहितो गो गोपता कृषभाषो कृष प्रिया अनिवर्ति निवेत्तात्मा संश्रेता श्रीमदृशिवा श्रीवत्स वत्सा श्रीवासा श्रीमवे श्रीमताम्बरा श्रीधल श्रीदल श्रेया श्रीमान् लोगत्रयाश्रया स्वो नन्दर् ज्योतिर्गणेशया विधेयात्मा सती चिन्न संशया उदेन सर्वदा स्थिरा भूषयो भूषणो भोधे विशोकशोकनाशना अच्युष्मानच्छिदः कुम्भो विशुद्धात्मा विशोधना अनिरुद्धोऽप्रदिरद प्रत्युम्नो मिलविक्रमा कालनीहावीर शौरीशौरगरीश्वर त्रिलोकात्मा त्रिलोके शक्केशभक्केशिहाकरी

महाक्रमो महाकर्मा महाप्रेधा महोरदा महाक्रतुर्मयज्ञ महा महायज्ञो महाकवि स्तव्यस्तव प्रियस्तोत्रम् स्तुति स्तोदारमप्रिया पूर्णः पूरैः पुण्यः पुण्यकीर्तिरणामया मनोऽसवस्ति तनु वसुप्रदा वसुप्रदो वासुदेवो वसुर्वसुमना कवी सद्गति सकृति सत्ता सद्बोधि सत्परायणा शूरसेनो यदुश्रेष्ठ यामुना बोधा वासो वासुदेव सर्वासुनिलयो नला दर्पः दर्पदो दुर्गो दुर्गरो पराजिला विश्वमूर्तिर् महामूर्तिर् दीप मूर्तिरमूर्तिमा अरेक सदानना सदा एको नैक सभा शून्य हृदा शीरजलसला अमानीमानतो दो मन्य लोकस्वामी त्रिलोकदृ सुमेधा मेधोधन्य सत्यमेधाधराधरा तेजो वृषो चितितर वरा प्रग्रहो विग्रहो विग्रो दिक्राव नैरशृङ्गो गजाग्रजा चतुर्मो चतुर्व्यूह चतुर्योग चतुर्गदे चतुरात्मा चतुर्भाव चतुर्भेदविदेकपा समाभक्तो निवृत्तात्मा दुर्जयो दुर्विक्रमा दुर्लभो दुर्गमो दुर्गो दुराभासो दुरारिः शुभाङ्गो लोकसारङ्गवत्मना इन्द्र कर्मा महाकर्मा कृतकर्मा कृदाकर्मा। कृदा कमा उद्भवत् सुन्दरः सुन्दर अर्को सुवर्णबिन्दुरक्षोभ्यः सर्ववादीश्वरेश्वरा महाकृतो महादत्तो महाभोधो महानिरी कुमुदः कुन्दर कुन्द पर्जन्यपावनोनिया अमृदासो मृभो सर्वज्ञः सर्वतोमुखा सुलभः सुब्रदुजिशत्रुता निद्रोदो वयोश्चामूराङ्गोधन सहसाक्षी सप्तधिक्व सप्तैः सप्तवाहन अमूर्तिरन भयक भयनो शन अनुगृहस्तु सूरो गुणबन् नृणोमः अदृद स्वदृद स्वास्य राघं शोभंश वर्धन भारवृत्तविधो योगि वि योपी सत् सर्वकामदा आश्रमश्च सुवर्णो वायुवादन दयुर्धयो धनुर्भेदो दण्डो यादम अपराजितः सर्वसभो नियन्धा नियमो यम सत्त्ववान् सत्यकल् सत्य सत्यधर्मपरायण अभिप्राय प्रियाखोग प्रियकल् प्रीतिवर्धना विहाय सगद ज्योति सुरभिदभिभो रिविर्विरोचन विर सूर्य सविधारविरोचन अनन्दो कुत सुगतो नैकजोऽग्रजा निर्विन्नः सदा नोगाधिष्ठानमद्भुता सना सनातनतमः कबिरः कबिर्या स्वस्ति दः स्वस्ति दः स्वस्ति स्वस्ति भुः स्वस्ति दक्षिणा अरोग्य चक्रे विक्रम्यो दीर्घशासना शब्दादिगच्छब्द सह शिशिरः शर्करीकरा अक्रोरक्ते शलो दक्षो दक्षिणश्रमिणम् वरा वित्तमोभिदभि पुण्यः शमनकृतना उत्तारणोस्तुतिः पुण्यो दुःस्वप्ननाशना वीरहारक्षणः सन्ध जीवनपर्यवस्थिता अनन्दरूपोऽनन्दर्षिजिदमन्युद्भयामः दिदिशो विधि दिशा अनादिर्बुभुवो लक्ष्मी सुवीरो रुधिरम् गदा जननो जन भीमो भीमपराक्रम आधारनिलयो दाद पुष्पः सप्रजाकर ऊर्ध्वः सत्पथाचारणध प्रणवपणा प्रमाणम् प्राणनिलय प्राणप्राणजीवन तत्त्वम् दत्तविधेकात्म जन्मृत्युचराधिका भूवसस्तरस्तार सविधा प्रविदामः यज्ञो यज्ञपदिर्यज्ञ यज्ञाङ्गो यज्ञवाघना यज्ञप्रत्यज्ञ यज्ञभुक्तज्ञसाधना यज्ञान्तकृत्यज्ञमन्नादेव च आत्मयो स्वयम् जाधो वैखानः सामगायन देवकी नन्दनः सक्षा शिरीशः पनासना शङ्खबन् नन्दगी चक्रे साङ्कधन्मा यथाङ्गवाणिरक्षोभ्य सर्वप्रभृता आत्मयो निः स्वयम् जात वै कानि सामधारेण देवदेवनन्दनः सिशीष पापदासन सङ्गबन् यदाङ्गपानिलक्षोभ्य सर्वप्रहरणायुध श्री सर्वप्रहरणायुध ॐ न महि वनमाली गरी शङ्गे शृङ्गे श्री सन्दगे श्रीमन्नारायणो विष्णु वासुदेवोऽक्षतु वनमाली गरी शाङ्गे शङ्गी चक्रे च नन्दगी श्रीमन्नारायणो विष्णु आसुदेवो वीरक्षतु वनमाली गदी शङ्गी शङ्गी चक्रे च नन्दगे श्रीमन्नारायणो विष्णु आसुदेवो वीक्षतु श्रीराम राम रामेदि रमे मनोरमे सहस्र नाम राम नाम राणरे श्रीराम राम रामे रवे रामे मनोरमे सहस्र नाम त्वम् रामनामराणने श्री रामनाम ൂർത്തേ സഹസ്രോ പുരുഷ കോത്രോവിന്ദീർത്തനം നല്ലൊരു അതിഗംഭീരമായിട്ട് വിഷ്ണോ സഹസ്രനാമം ചൊല്ലി Let medical.